नमो नमः। सप्तमीकक्षायाः रुचिरापाठ्यपुस्तके अष्टमः पाठः त्रिवर्णध्वजः इति। अस्य पाठस्य अभ्यासभागः अस्माभिः पठनीयः वर्तते। तस्य विषये पाठे किम् उच्यते इति तु अस्माभिः पूर्वं पठितं भागद्वये। तत्र प्रथमः विभागः अभ्यासभागस्य शुद्धकथनस्य समक्षम् आम्, अशुद्धकथनस्य समक्षं न इति लिखत। शुद्धं नाम समीचीनं सही, अशुद्धं नाम गलत्। तत्र यद्वाक्यं शुद्धं वर्तते तस्य समक्षम् आम्, अशुद्धस्य समक्षं न इति लेखनीयं। तत्र प्रथमं वाक्यम्, अस्माकं राष्ट्रध्वजे 3 वर्णाः सन्ति। सम्यक् खलु? अस्माकं राष्ट्रध्वजे 3 वर्णाः सन्ति। आम्। ध्वजे हरिद्वर्णः शान्तेः प्रतीकः अस्ति। पाठं स्मरन्तु। अस्माकं ध्वजे यः हरिद्वर्णः सः समृद्धेः प्रतीकः, न तु शान्तेः। अतः इदं वाक्यम् अशुद्धम्। अतः न इति उत्तरम्। शान्तेः प्रतीकः कः वर्णः तर्हि? श्वेतवर्णः शान्तेः प्रतीकः। तृतीयं वाक्यं, ध्वजे केसरवर्णः शक्त्याः सूचकः अस्ति। आम्, इदं सम्यक्। चक्रे 30 अराः सन्ति। संस्कृतसङ्ख्याः जानन्ति इति चिन्तयामि। 30 नाम किं? 30 इत्यर्थः। कृपया सर्वेपि सङ्ख्याः स्मरन्तु। 30 तु प्राक् कथं सङ्ख्याः आगच्छन्ति? दशसङ्ख्याः 21, 22, 23, 24, 25, 26, 27, 28, 29, 30 इति एवं सङ्ख्याः। तत्र अस्माकं ध्वजे 30 अराः न, अर्थात् अस्माकं ध्वजे यच्चक्रं तस्मिन् 30 अराः न सन्ति, अपि तु 24 अराः सन्ति। अतः इदं वाक्यम् अशुद्धम्। अतः वाक्यस्य पुरतः अस्माभिः न इति उत्तरं लिख्यते। अग्रिमं वाक्यं, चक्रं प्रगतेः द्योतकम्। ध्वजे नीलवर्णे यच्चक्रं वर्तते तत् प्रगतेः द्योतकम्। इदं तु सत्यम्। आम्। अग्रे अभ्यासभागस्य द्वितीयः भागः, अधोलिखितेषु पदेषु प्रयुक्तां विभक्तिं वचनञ्च लिखत। अर्थात् अधः कानिचित् पदानि दत्तानि, तेषां विभक्तिः वचनञ्च छात्रैः लेखनीयं। तत्र यथा रामः इति शब्दः उच्यते, तर्हि रामः इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनं, रामस्य अकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तिः एकवचनं। रामाभ्याम् इति यदि दीयते तर्हि अकारान्तपुल्लिङ्गशब्दस्य तृतीया, चतुर्थी, पञ्चमी इति विभक्तित्रिषु समानं रूपं भवति द्विवचने। अधुना अभ्यासभागं पश्यामः। 3 इति शब्दस्य त्रयाणाम् इति एकं रूपं, तच्च रूपं षष्ठीविभक्त्यन्तं बहुवचनञ्च। अग्रे समृद्धेः, समृद्धिः इति इकारान्तस्त्रीलिङ्गशब्दः, तस्य षष्ठी विभक्तिः एकवचनरूपं समृद्धेः इति। वर्णानां, वर्णः इति अकारान्तपुल्लिङ्गशब्दः रामशब्दवद्भवति, षष्ठी विभक्तिः बहुवचनम्। उत्साहस्य, रामस्य अर्थात् अकारान्तशब्दः, षष्ठी विभक्तिः
एकवचनं। नागरिकैः अकारान्तपुल्लिङ्गशब्दः रामैः वत् तृतीया विभक्तिः बहुवचनं। सात्विकतायाः सात्विकता इति आकारान्तस्त्रीलिङ्गशब्दः लताशब्दवत् षष्ठी विभक्तिः एकवचनं। प्राणानाम् अकारान्तपुल्लिङ्गशब्दः प्राण इति तस्य षष्ठी विभक्तिः बहुवचनरूपं प्राणानाम् इति। सभायां सभा इति आकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनरूपम्। अत्र समृद्धि इति शब्दः एवं भवति। षष्ठी विभक्त्यन्तं रूपम् एवं समृद्धेः समृद्ध्योः समृद्धीनाम् एवम् अत्र सर्वेषामपि दत्तशब्दानां रूपाणि तस्यां विभक्तौ दर्शितम्। अग्रिमः भागः अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन उत्तरत। अर्थात् केचन प्रश्नाः अत्र पृष्टाः मया पृच्छ्यन्ते, तेषाम् एकवाक्येन उत्तरं लेखनीयं। प्रथमः प्रश्नः, अस्माकं ध्वजे कति वर्णाः सन्ति? अस्माकं ध्वजे 3 वर्णाः सन्ति। अत्र उत्तरं तु एकशब्देनापि वक्तुं शक्यते, परन्तु वाक्यरचना अपि आगच्छेत्। अतः मया वाक्यं सम्पूर्णम् अपि उच्यते उत्तररूपेण। त्रिवर्णे ध्वजे शक्त्याः सूचकः कः वर्णः? त्रिवर्णध्वजे शक्त्याः सूचकः केसरवर्णः। अशोकचक्रं कस्य द्योतकम् अस्ति? अशोकचक्रं प्रगतेः न्यायस्य च द्योतकम् अस्ति। त्रिवर्णः ध्वजः कस्य प्रतीकः? अस्माकं त्रिवर्णध्वजः स्वाधीनतायाः राष्ट्रगौरवस्य च द्योतकः अस्ति, प्रतीकः अस्ति। अग्रिमः भागः अधोलिखितानां प्रश्नानाम् उत्तराणि एकवाक्येन उत्तरत। अर्थात् क्षम्यताम्, अस्मिन् भागे एकपदेनैव उत्तरं लेखनीयम्। अर्थात् प्रश्नस्य उत्तरम् एकपदेन वक्तव्यमासीत्। अस्मिन् भागे प्रश्नस्य उत्तरं वाक्येन दातव्यं। यथा अस्माकं ध्वजस्य श्वेतवर्णः कस्य सूचकः अस्ति? अस्माकं ध्वजस्य श्वेतवर्णः सत्यस्य सूचकः अस्ति। अग्रिमः प्रश्नः, अशोकस्तम्भः कुत्र अस्ति? अशोकस्तम्भः सारनाथे अस्ति। त्रिवर्णध्वजस्य उत्तोलनं कदा भवति? त्रिवर्णध्वजस्य उत्तोलनं स्वतन्त्रतादिवसे गणतन्त्रदिवसे च भवति। अशोकचक्रे कति अराः सन्ति? अशोकचक्रे 24 अराः सन्ति। अग्रिमः भागः अधोलिखितवाक्येषु रेखाङ्कितपदानि आधृत्य प्रश्ननिर्माणं कुरुत। अत्र कानिचित् वाक्यानि दत्तानि, तेषु वाक्येषु केषाञ्चित् शब्दानाम् अधः रेखा दृश्यते। यस्य शब्दस्य अधः, जिस शब्द के नीचे रेखा है, उस शब्द को लेकर के हमें एक प्रश्न बनाना है। यथा प्रथमं वाक्यम्, अस्माकं त्रिवर्णध्वजः विश्वविजयी भवेत्। अत्र अस्मिन् वाक्ये त्रिवर्णध्वजः इति अस्य शब्दस्य अधः रेखा वर्तते। अतः प्रश्नवाचकः शब्दः सः भवेत्। अतः प्रश्नः एवं भवति, अस्माकं कः विश्वविजयी भवेत् इति। अस्माकं त्रिवर्णध्वजः विश्वविजयी भवेत् इति उत्तरम्। अग्रिमं
स्वधर्मात् प्रमादं वयं न कुर्याम। अत्र वाक्ये प्रमादम् इति वाक्यस्य अधः रेखा। अतः प्रश्नः एवं भवति, स्वधर्मात् कं वयं न कुर्याम प्रमादं। प्रमादम् इति द्वितीयाविभक्त्यन्तं रूपम् आसीत्, अतः अत्र कम् इति द्वितीयाविभक्त्यन्तं प्रश्नवाचकः शब्दः। तृतीयः प्रश्नः, एतत् सर्वम् अस्माकं नेतॄणां सद्बुद्धेः सत्फलम्। अत्र अस्मिन् वाक्ये सद्बुद्धेः इति वाक्यस्य पदस्य अधः रेखा आकृष्टा। प्रश्नः एवं भवति, एतत् सर्वम् अस्माकं नेतॄणां कस्याः सत्फलम्? उत्तरं सद्बुद्धेः इति। शत्रूणां समक्षं विजयः सुनिश्चितः भवेत्। शत्रूणाम् इति शब्दः अस्माभिः इदानीं प्रश्नवाचकशब्दरूपेण परिवर्तनीयः। तत्र केषां समक्षं विजयः सुनिश्चितः भवेत् इति प्रश्नः भवति। तत्र प्रथमस्य वाक्यस्य अर्थः ज्ञायते इति चिन्तयामि। अस्माकं त्रिवर्णध्वजः विश्वविजयी भवेत्, अर्थात हमारा त्रिवर्णध्वज विश्वविजयी रहे। द्वितीयं वाक्यमासीत् स्वधर्मात् प्रमादं वयं न कुर्याम, अर्थात हमें अपने धर्म से प्रमाद नहीं करना चाहिए। तृतीयं वाक्यम् आसीत् एतत् सर्वम् अस्माकं नेतॄणां सद्बुद्धेः सत्फलम्। इदं सर्वम, यह जो कुछ भी है वह सब हमारे अच्छे नेताओं के अच्छी बुद्धि का सत्फल है। शत्रूणां समक्षं विजयः सुनिश्चितः भवेत्। शत्रुओं के समक्ष में विजय सुनिश्चित हो रहनी चाहिए इति वाक्यस्य अर्थः। अग्रे उदाहरणानुसारं समुचितैः पदैः रिक्तस्थानानि पूरयत। अत्र एकम् उदाहरणं दीयते, तम् अनुसृत्य सम्पूर्णानां प्रश्नानाम् उत्तराणि लेखनीयानि। तत्र यथा पट्टिका इति पट्टिका इति शब्दः, तस्य षष्ठी विभक्तिः अस्माभिः लेखनीया। पट्टिकायाः, पट्टिकयोः, पट्टिकानाम् इति। अग्निशिखा इति शब्दः आकारान्तः, तस्य शब्दस्य सप्तमी विभक्तिः अग्निशिखायाम्, अग्निशिखयोः, अग्निशिखासु इति। ऊर्जा इति चतुर्थी विभक्तिः, तस्य ऊर्जायाः, ऊर्जाभ्याम्, ऊर्जाभ्यः, क्षम्यताम्, ऊर्जायै, ऊर्जाभ्याम्, स्मरन्ति वा? एकवारम् आकारान्तशब्दं स्मरामः। लता लते लताः, लतां लते लताः द्वितीया विभक्तिः। तृतीया लतया लताभ्यां लताभिः, लतायै लताभ्यां लताभ्यः, लतायाः लताभ्यां लताभ्यः, अर्थात् ऊर्जायै ऊर्जाभ्याम् ऊर्जाभ्यः इति समीचीनम्। अहिंसा इति आकारान्तः शब्दः, तस्याः द्वितीया विभक्तिः अहिंसाम्, अहिंसे, अहिंसाः। सफलता पंचमी विभक्तिः, सफलतायाः, सफलताभ्यां, सफलताभ्यः इति। आकारान्तः सफलता शब्दः स्त्रीलिङ्गः। सूचिका आकारान्तः स्त्रीलिङ्गशब्दः तृतीया विभक्तिः। सूचिकया, सूचिकाभ्यां, सूचिकाभिः इति रूपाणि।
अत्र आकारान्तस्त्रीलिङ्गशब्दः कथं भवति इति दर्शितं। कृपया सर्वेपि इदं शब्दं कण्ठे धरन्तु। एकवारम् अहं केवलं पठामि। प्रथमा विभक्तिः लता लते लताः, द्वितीया विभक्तिः लतां लते लताः, तृतीया विभक्तिः लतया लताभ्यां लताभिः, चतुर्थी विभक्तिः लतायै लताभ्यां लताभ्यः, पंचमी लतायाः लताभ्यां लताभ्यः, षष्ठी विभक्तिः लतायाः लतयोः लतानां, सप्तमी विभक्तिः लतायां लतयोः लतासु, संबोधनं हेलते हेलते हेलताः इति। तत्र इन शब्दों को ध्यान में रखने के लिए बहुत सारे उपाय हैं। जैसे कि इन शब्दों में एक कोई सा भी अच्छा सा राग डाल लें आप। गाना गाने का अगर शौक़ है और नहीं भी है, गुनगुनाने का शौक़ है, तो कुछ भी राग डाल के इन शब्दों को हम बहुत ही आसानी से याद कर सकते हैं। अत्र कथं रूपाणि सिद्धानि इति दर्शितं। यथा प्रथमा विभक्तौ लत् इति शब्देन सह आकारः मिलितः। लता लते इत्यत्र एकारः, अर्थात् सप्तविभक्तिषु अपि लत् इति शब्देन सह यद् दृश्यते, यथा आभ्याम् आभिः आभ्यः आनाम् आसु अयोः आयाम् इत्यादि, तत्सर्वमपि विभक्तिः, अर्थात् सु औजस् अम् औक्षस् टाभ्याम्भिस् एवं विभक्तीनां योजनेन लता लते लताः इत्येवं रूपाणि सिद्धानि भवन्ति। अर्थात ज़्यादा सोचने की ज़रूरत नहीं है, बस इतना बताया जा रहा है कि लता एक जो शब्द है उसके 7 विभक्तियों में रूप कैसे बनते हैं। तो यहाँ पे बस इतना बता रहे हैं कि यथार्थ रूप से वो लत ऐसा एक प्रातिपदिक नहीं, वो यथार्थ रूप से लता ही प्रातिपदिक है, लेकिन यहाँ पे ऐसा दिखाया जा रहा है कि लत इस शब्द के साथ में ऐसे 21 विभक्तियाँ जुड़ी हैं, ऐसी 21 विभक्तियाँ जुड़ी हैं, आ ए आहा आम ए आ आहा ऐसे, और उन्हीं का रूप ऐसा है संस्कृत में सु औजस अम औक्षस टाभ्याम्भिस् ङेभ्याम्भ्यस् ङसिभ्याम्भ्यस् ङस् ओस् आम ङी ओस् सुप ऐसे। तो उनको जब हमने लता शब्द के साथ मिलाया इन 21 विभक्तियों को, तो हमें लता एक शब्द के इतने सारे रूप मिल गए। आगे जाके हम इन सब चीज़ों को बहुत ही विस्तार से जानेंगे। अग्रे उदाहरणानुसारं समुचितैः पदैः रिक्तस्थानानि पूरयत। यथा एकः शब्दः दीयते, तस्य अस्माभिः एषः भागः पूर्वं समापितः वर्तते। यत् अग्निशिखा ऊर्जा हिंसा सफलता सूचिका, एतत् सर्वमपि अस्माभिः समापितं पूर्वम्, अतः वयं पुनः न पठामः। भवन्तः यद् मया पाठितं तत् सम्यक् वा न वा इति एकवारं पश्यन्तु। अग्रे समुचितमेलनं कृत्वा लिखत, अर्थात् का ख इति विभागद्वयं, तत्र किञ्चित् लिखितं वर्तते भागद्वयेपि। केन सह किं लेखनीयम् इति वक्तव्यं। केसरवर्णः कस्य प्रतीकः, शौर्यस्य त्यागस्य च सूचकः। हरिद्वर्णः सुषमायाः ऊर्जस्वितायाः च सूचकः। अशोकचक्रं प्रगतेः न्यायस्य च प्रवर्तकम्। त्रिवर्णध्वजः स्वाधीनतायाः
राष्ट्रगौरवस्य च प्रतीकः। त्रिवर्णध्वजस्य स्वीकरणं 12 जुलै मासे 2017-901 वर्षे जातम् इति जातम्। एवम् अस्माभिः त्रिवर्णध्वजः इति पाठस्य अभ्यासभागोऽपि समापितः। धन्यवादाः।